विगते व्याख्याने अस्माभिः वेदसिद्धान्तविषये चिन्तनं कृतं। वेदस्य अन्तः सिद्धान्तः इति अस्माभिः व्याकरणदृष्ट्या वेदान्तपदस्य व्याख्यानं तु कृतं, किन्तु अस्य वेदान्तविषयस्य सारः अपि अस्माभिः उक्तं किल। अत्र तावत् 4 महावाक्यानि उपनिषत्सु उपवर्णितानि। तानि च कानि इति जिज्ञासा भवत्येव। प्रथमं तावत् प्रज्ञानं ब्रह्म। प्रज्ञानं नाम किं? प्रकर्षरूपेण ज्ञानम् इति प्रज्ञानं। प्रकर्षः कः? यथा चुम्बकस्य तादृशी शक्तिं वयं अङ्गीकुर्मः, अर्थात् चुम्बके तादृशी शक्तिर्भवति या शक्तिः लोहकणानाम् आकर्षयति। एवं प्रज्ञानेऽपि प्रकर्षणं भवति। न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते। ज्ञानं पवित्रतमं स्वीकृतमस्ति, अतः प्रकर्षं ज्ञानम् इति प्रज्ञानं तदेव ब्रह्म भवति इति प्रथमतया सामान्यतया चिन्तनं भवति। किन्तु अद्य मुख्यतया तत्त्वमसि इति वाक्यस्य व्याख्यानं करिष्यामः, किन्तु सामान्यरूपेण प्रास्ताविकतया चिन्तयामः। ततः परं प्रज्ञानं ब्रह्म इति प्रथमं महावाक्यं। द्वितीयं च अहं ब्रह्मास्मि। अहं ब्रह्मास्मि इति बोधः। तृतीयं तत् त्वम् असि इति बोधः जायते, तत् त्वम् असि इति। अनन्तरम् अयमात्मा ब्रह्म इति 4 वाक्यानि वेदान्तशास्त्रे उपनिषत्सु यानि वर्णितानि, तेषां वाक्यानाम् अत्र विशेषतया चिन्तनं क्रियते। तत्र त्रितया अर्थात भावत्रयैः विचारत्रयैः अत्र तत्त्वमसि इति पदस्य व्याख्यानं भवति। प्रथमतया वयं व्याकरणदृष्ट्या चिन्तनं कुर्मः। तत् इति पदार्थः तत् संकेतार्थे भवति। तर्हि तत् इति सः इति वक्तुं शक्यते। तत् इति नपुंसकलिङ्गे, ब्रह्मपदं नपुंसकलिङ्गे अस्ति, अतः तत् ब्रह्म। त्वम् असि, तर्हि तत् ब्रह्म अस्ति इति स्यात्। त्वम् असि इति स्यात्। व्याकरणदृष्ट्या तु तत्र वाक्यभेदः जायते, वाक्यद्वयम् अनुभूयते, किन्तु अभेदतत्त्वप्रदर्शनार्थं वेदान्ताचार्यैः विषयस्य उपस्थापनं क्रियते भो। प्रथमतया तत्र समानाधिकरण्यश्च विशेषणविशेष्यता। समानाधिकरण्यं नाम किं? समानाधिकरणता या भावाः, समानाधिकरणताया भावाः समानाधिकरण्यं। समानता इति कथं? तस्मिन् त्वयि च कश्चन भेदः नास्ति। यो हि तत्र विषयः त्वयि अस्ति, स हि विषयः तस्मिन् अस्ति इति बोधः जायते। किन्तु समानाधिकरणेन समानरूपताङ्गीकरणेन अत्र तत् त्वम् असि इति पदार्थः। असि इति मध्यमपुरुषस्य एकवचने प्रयोगः। तत् इति भिन्नं, त्वम् इत्यपि भिन्नं भाति। प्रथमतया यदा साधना क्रियते, संयमः क्रियते, संयमे तावत् धारणा भवति, ध्यानं भवति, अनन्तरं समाधिर्जायते। तत्रापि संप्रज्ञातसमाधि असंप्रज्ञातसमाधिरिति। किन्तु अत्र तत्त्वमसि इति वाक्ये तावत् बोधाय वयं चिन्तयामः। साधारणतया हिन्द्यां बालाः उत्तरभारते जानन्ति, बोधं च तेषां सम्यक् हिन्द्यामेव भवति। किन्तु यतः देवभाषा राष्ट्रीय संस्कृत संस्थाने इदानीं केन्द्रीय संस्कृत विश्वविद्यालये ये छात्राः सन्ति, तेषां व्याख्यानं तु संस्कृत माध्यमेन एव
विधेयमिति लक्ष्यम् आधृत्य अस्माभिः अत्र चिन्तनं कृतमस्ति, किन्तु बोधार्थं हिन्द्यामपि वक्तुं शक्यते। तुलसीदासस्य यदि अभिमतं वयं स्वीकुर्मः तदा तु हिन्द्यामेव तेन रामायणं लिखितं किल। अतः उच्यते जो जाने वो देई जनाई, जो जाने वो देई जनाई, वह तुम ही हो जाई, वह तत् तुम हो जाई असीति भावः अत्र आयाति। किन्तु शंकराचार्येण ब्रह्मणः जीवस्य अभेदता अंगीकृता। वेदान्तस्य सिद्धान्तः अद्वैत वेदान्तस्यैव प्रधानतया अंगीक्रियते। अतः आचार्यवर्यैः आदिशंकराचार्यैः अत्र उच्यते। किन्तु तेषां मूलग्रन्थेषु तावत् साधारणतया इदम् उद्धरणं न मिलति, किन्तु परम्परायां वर्तते। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिशः, श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिशः, सत्यं ब्रह्म जगन्मिथ्या जीवो ब्रह्मैव नापरः, सत्यं ब्रह्म जगन्मिथ्या जीवो ब्रह्मैव नापरः। सत्यं ब्रह्म, ब्रह्म तत्वं सत्यं। तत्र प्रज्ञानं ब्रह्म इत्यत्र ज्ञानं, ज्ञानाधिकरणमात्मा इति नैयायिकाः, किन्तु वेदान्तिनः वैयाकरणस्तावत् आत्मा ज्ञानम्, अत्र अभेदः अस्ति। अभेदं वयं स्वीकुर्मः, वेदान्तिनोऽपि अभेदं स्वीकुर्वन्ति। अतः बृहधातोः तत्र बृहणे अर्थे मन प्रत्ययः भवति औणादिकः, तदा ब्रह्मनिति पदस्य रूपं जायते। ब्रह्मनकारस्य लोपः भवति, नपुंसकलिङ्गे तावत् ब्रह्म इति पदमस्ति, नाम व्यापकं तत्त्वं, ज्ञानात्मकं तत्त्वम्। अथ च अहं ब्रह्मास्मि, अहमिति ब्रह्मास्मि, तद् ब्रह्मास्मि इति अत्र अस्मिन् महावाक्यार्थे बुध्यते, भेदः नास्ति। किन्तु तत्त्वमसि इति मुख्यम् अत्र अद्य विचारणीयं वाक्यमस्ति। तत् इत्युक्ते संकेतः क्रियते, तद्ब्रह्म, तद्ब्रह्म त्वम् असि, तद्ब्रह्म त्वमसि, त्वयि च ब्रह्मणि च नास्ति कश्चन भेदः। अत्र विशेष्य विशेषणता इति मया उच्यते, सिद्धान्ताचार्यैः उच्यते, वेदान्तिभिः उच्यते। प्रथम तावत् समानाधिकरण्यश्च, द्वितीयतया विशेषण विशेष्यता। तत्र विशेषणं किं, विशेषं च किं? विशेषणं त्वं पदार्थः, विशेष्यः तत्पदार्थः। त्वं विशेषणीभूतः तत्पदार्थे अन्वेति, अर्थात् तत्र अभेदो जायते। त्वयि च तस्मिन् च भेदः नास्ति इति। आधुनिके काले तावत् बालकाः विज्ञानेन वा अथवा लौकिकेन उदाहरणेन वा अवगच्छन्ति। प्राचीन काले दत्तावधानिनः, शतावधानिनः, सहस्रावधानिनः सम्यक् समाधौ उपविश्य आचार्याः ओंकारस्य प्रयोगशालाम् उपविश्य तत्त्वज्ञानिनः भवन्ति। इदानीं तु तत्त्वज्ञानस्य प्रयोगशाला भवति, प्रयोगशालायां तु भौतिकपदार्थानाम् एव परीक्षणं क्रियते। किन्तु वयं तु साधनायाः या प्रयोगशाला ओंकारस्वरूपिणी वर्तते, ओंकार एव सर्वावाग् इति, तदा वयं चिन्तयामः तत्र विशेषणं त्वं पदार्थः, विशेषं च तत्पदार्थः। एवञ्च अनयोः सम्बन्धः एकः कथं भवति, अनयोः समानता समानाधिकरण्यं कथं भवति इति जिज्ञासा भवति। अतः उत्तरमायाति, यथा लोहपिण्डे यदि लोहपिण्डस्य तप्तीकरणं क्रियते, अतप्तः लोहपिण्डः तप्तीक्रियते, तदा लोहपिण्डे अग्नेः विद्यमानता भवति। लोहपिण्डात् अग्नेः भिन्नः न कर्तुं शक्यते किल। अतः लोहपिण्ड अग्निलोहपिण्डयोः अथवा अग्नेः लोहस्य च अभेदः अस्ति। तप्ते पिण्डे वयम् इत्थम् अनुभवं कुर्मः। एवमेव
अतः सातत्य गमने इति आत्मा गमनं नाम बोध बोधश्च ज्ञानम् एवञ्च प्रज्ञानं ब्रह्म इति यदुक्तम् आत्मनि विषये ब्रह्मणि विषये च प्रज्ञानं ब्रह्म तर्हि प्रज्ञानं नाम आत्मा ब्रह्म अनयोः तत्र ऐक्यम् अस्ति अभेदः अस्ति विशेषण विशेष्य भाव संबंधः अस्ति एकम् अन्यदपि उदाहरणं स्वीकुर्मः यथा कृष्णः सर्पः अत्र कृष्णः इति विशेषणं सर्पः इति विशेषम् अनयोः ऐक्यमेव अस्ति न्यायशास्त्रे नीलो घटः इति पदार्थे नीलत्वावच्छिन्नः घटः नीलत्वं नाम किं तत्र नीलत्वं विशेषणमस्ति अवच्छिन्नः घटः किं विशेषमस्ति अनयोः अभेद संबंधः भवति घटात् नीलत्वं नैव दूरीकर्तुं शक्यते तर्हि नीलत्वावच्छिन्नः घटः विशेषयोः कश्चन तादात्म्य संबंधः भवति इत्थमेव तत्पदार्थे अत्र त्वं पदार्थः अन्वेति ऐक्य भावम् आप्नोति भेदः नास्ति अद्वैतः अस्ति अतएव यत् शंकराचार्याणां परंपरायाम् आचार्यवर्यैः उच्यते सत्यं ब्रह्म व्यापकं तत्त्वं ज्ञानात्मकं तावत् सत्यमेव अस्ति किल जगन् मिथ्या नाम रूपात्मकं जगत् भवति तच्च असत्यमेव सत्यं तावत् सत्यमेव भवति सते हितं विद्यमाने तत्त्वे हितमिति सत्यं सत्यं ज्ञानम् अनन्तं ब्रह्म अतः ब्रह्म तत्त्वस्य व्यापके अर्थे बोधः भवति अहम् अतीव रमणीयतया एकं तत्त्वमपि उपस्थापयामि यथा जलं वयं ब्रह्म स्वीकुर्मः कथमित्येत् अन्नं वै ब्रह्म विजानीयाम जलं वै ब्रह्म विजानीयाम तत्तर्हि अन्नं विना जीवनं न चलति जलं विनापि जीवनं न चलति जलस्य विश्लेषणं कृत्वा वैज्ञानिकैः उच्यते अयि भो जल इत्यस्य पदार्थे H2O इति सूत्रं भवति H इत्यस्य अर्थः हाइड्रोजन द्विगुणितं भवति हाइड्रोजन गैस पदार्थः वाष्पीभूतः भवति सः एवञ्च हाइड्रोजन इत्यस्य अल्पभारता भवति भारे अल्पता भवति ऑक्सीजन इत्यस्मिन् भारस्य आधिक्यं भवति अतः ऑक्सीजन प्राणवायुः अधोभागे भवति हाइड्रोजन उपरि भागे भवति अनयोः यदि सम्मेलनम् एकस्मिन् पात्रे क्रियते तर्हि जलं भवति इत्थमत्र तत्र जले तावत् भेदः नास्ति सागरस्य जले बहवः बिन्दवः सन्ति एकस्मिन् बिन्दौ यदि परीक्षणं कुर्मः बहुत तत्र अधिके जले बिन्दूनां समवाये जले संघे जलेपि यदि वयं परीक्षणं कुर्मः तत्र परीक्षणे एकरूपता भवति H2O इति सूत्रमेव घटितं भवति इत्थमेव आत्मनि बिन्दुरूपेण यदि वयं परीक्षणं कुर्मः तर्हि तत्रापि H2O एव भवति अर्थात् हाइड्रोजन द्विगुणितं भवति ऑक्सीजन इति च एकगुणितं भवति मिलित्वा जलं भवति इत्थमेव अत्र वैज्ञानिक दृष्ट्या तावत् भौतिक पदार्थस्य एव ज्ञानं भवति अत्र तावत् आध्यात्मिक दृष्ट्या चिन्तनं कुर्मः अतः आध्यात्मिक दृष्ट्या आत्मनि च ब्रह्मणि च कश्चन भेदः नास्ति एकस्मिन् बिन्दौ ये गुणाः सन्ति त एव गुणाः तत्र सागरे बिन्दूनाम् अथवा अन्यदुदाहरणं स्वीकुर्मः सूर्यः अंशुमान् उच्यते अंशुमान् इत्युक्ते किरणाः मयूखाः सूर्ये सन्ति एकः तत्र मयूखः सूर्यात् आगच्छति एकः किरणः सूर्यात् आगच्छति बहवः किरणाः बहवः मयूखाः सूर्यात् आगच्छन्ति यथा जीवाः बहवः भवन्ति तत्र यथा एकस्मिन् घटे जलम् अन्यस्मिन् अपि घटे जलं भवति तर्हि एकस्यापि सूर्यस्य बिम्बे भावेन सर्वेषु घटेषु दर्शनं भवति इत्थमेव एकस्य ब्रह्मणः सर्वेषु जीवेषु सत्ता भवत्येव जीवे च ब्रह्मणि च कश्चन भेदः नास्ति कथमिति चेत् समवाय संबंधत्वात् इति नैयायिकाः वदन्ति किन्तु अत्र ऐक्यभावः नाम समानाधिकरण्यः अथ च विशेषण विशेष्य भावः तृतीय पदार्थ अपि अत्र आयाति लक्ष्य लक्षण भावैश्च
लक्ष्यं किं तत्र तत्पदार्थः लक्ष्यमस्ति लक्षणं किं त्वं पदार्थः अनयो ऐक्यभावः लक्षणभावश्च उच्यते इत्थञ्च तत्र तात्पर्यं प्रत्यगात्मा इंडिविजुअल सोल इति उच्यते व्यक्तिगत आत्मनः अथवा जीवस्य शिवे ऐक्यरूपता भवति जीवः शिवायते कदा यदा च तत्त्वमसि इति महावाक्यस्य बोधः भवति साधना वेलायां तत्र ऐक्यभावः शास्त्रचिन्तन वेलायां च ऐक्यभावः नाम ब्रह्मणि जीवे च कश्चन भेदः नास्ति इति ज्ञानं भवति एवञ्च अत्र अयमेव विषयः व्यापकतया टीका प्रटीकाभिः अथवा साररूपेण विस्तररूपेण वा विधीयते एव अधुना उपसंहरामः तत् इत्यस्य कः अर्थः तत् इत्युक्ते ब्रह्म असि इत्यस्य कः अर्थः त्वम् इत्यनेन असि इत्यस्य पदार्थस्य अन्वयः भवति किन्तु तत् पदार्थस्य असि यदि अन्वयः भवति तर्हि एकरूपता भवति तत् ब्रह्मणि अथ च त्वयि आत्मनि नास्ति भेदः एवञ्च आत्मनः परमात्मनश्च यः ऐक्यभावः विशेषण विशेष भावेन लक्ष्य लक्षण भावेन अथवा समानाधिकरण्येन जायते तदा वयं वदामः तत्त्वमसि इत्थमेव तत्र अत्र गोरक्षनाथ परंपरायां नाम शिव गोरक्ष परंपरायामपि अयं विषयः विवेचितः शब्द ब्रह्म इति ते स्वीकुर्वन्ति यथा वैयाकरणः शब्द ब्रह्मणि विश्वासः भवति शब्दः अस्माकं प्रमाणं भवति एवञ्च ते वदन्ति मंत्र रूपः शब्दः शिष्यस्य कर्णयोः मध्ये गच्छति ध्वनिरूपेण सोऽयं ध्वनिः स्फोटः भवति नित्यः भवति अतः अत्र विचार्यते लौकिकस्य वस्तुनः उदाहरणं दत्वा यतः तेषां मास कम्युनिकेशन भवति स्म अत्र तावत् शास्त्राणां क्लास कम्युनिकेशन भवति मास इत्युक्ते बहुनां जनानां कृते बोधः भवतु क्लास इत्युक्ते श्रेण्यानां जनानां छात्राणां कृते बोधः भवतु अतः क्लास मास दृष्ट्या अर्थात वर्गः कक्षा दृष्ट्या भवति विस्तर दृष्ट्या सभायां तत्र जनसभायाम् उच्यते स्म अतः लौकिकस्य वस्तुनः उदाहरणं दत्वा शिवाचार्याः गोरक्षनाथः वदन्ति किं वदन्ति इति जिज्ञासा भवति शब्द हि ताला शब्द हि कूचे शब्द ही ताला शब्द ही कूची शब्द शब्द में समाया शब्द शब्द में समाया जब ताला कूची एक भया जब ताला कूची एक भया तब तत्त्वम् असि इति रूप जान लिया कथं ज्ञातम् यदा तालकरूपः कस्य स्थानीयः तालकरूपता ब्रह्मणः स्थानीया वर्तते कुञ्चिकारूपता कस्य स्थानीया त्वं रूपता वर्तते त्वं ब्रह्म अर्थात अनयोः ऐक्यं भवति तर्हि तालकम् उद्घाटितं भवति एवञ्च तत्र ब्रह्म इत्युक्ते भ्रान्तिः यदा व्यपगता भवति दूरी भवति ईश्वरस्य जीवस्य यथा जीवः शिवायते शिवजीवयोर्मध्ये भेदः नास्ति अस्य विषयस्य प्रतिपादनं तुलसीदासेनापि हिन्द्यां रमणीयतया कृतः अस्ति कथमिति चेत् ईश्वर अंश जीव अविनाशी ईश्वर अंश जीव अविनाशी चेतन विमल सुख राशि चेतन ब्रह्म रूपमस्ति चेतन आत्मापि अस्ति अनयो भेदः नास्ति इति तेषां तात्पर्यं भवति एवञ्च जीव शिवयोः भेदः नास्ति ब्रह्मणः जीवस्य च भेदः नास्ति इति शंकराचार्यैः यदुक्तं तत्र सिद्धान्तरूपेण यदुक्तं तदेव अत्र व्यापकतया अन्यैः आचार्यैः पुष्टीकृत्वा विभिन्नैः उदाहरणैः विषयस्य प्रतिपादनं क्रियते अत्र
अस्माभिः लौकिकदृष्ट्या क्लास् मास् भवति, कदाचित् क्लास् भवति इत्युक्ते कक्षा वर्गरूपा भवति, अल्पीयांश छात्राः शृण्वन्ति। अत्र तावत् फेसबुक माध्यमेन, यूट्यूब माध्यमेन अथवा ट्विटर माध्यमेन जनेषु अपि अस्माकं चिन्तनम्, अस्माकं विषयस्य प्रतिपादनं, विश्लेषणं, संश्लेषणं च गच्छति इति कृत्वा लौकिकम् उदाहरणं तत्र पारलौकिकम् आध्यात्मिकम् उदाहरणं च दत्त्वा अत्र परम्परायां यदस्ति प्रशिक्षणं शिक्षणं वा तदत्र प्रतिपादितम्। ओम शं